हरे कृष्णा। आज हम आदि शंकराचार्य द्वारा रचित श्री गुरु पादुका स्तोत्रम का रिकॉर्डिंग करने जा रहे हैं। हरे कृष्णा। अनंत संसार समुद्र तार नौकायिताभ्यां गुरु भक्तिदाभ्यां वैराग्य साम्राज्यद पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। कवित्ववाराशि निशाकराभ्यां दौर्भाग्यदावां बुधमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। नताययो श्री पतितां समीयुः कदाचिदप्याशु दरिद्रवर्याः मूकश्च वाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। नालीकनिकाश पदारुताभ्यां नानाविमोहादि निवारिकाभ्यां नामजनाभीष्ट ततिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। नृपालिमौलि व्रजरत्नकान्ति सरिद्विराजज झषकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्क्तेः नमो नमः श्री गुरुपादुकाभ्याम्। पापान्धकारार्क परम्पराभ्यां तापत्रयाहीन्द्र खगेश्वराभ्यां जाड्याब्धि संशोषण वाडवाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। शमादिषट्क प्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्यां रामाधवाङ्घ्रि स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। स्वार्चापराणाम् अखिलेस्तदाभ्यां स्वाहा सहायाक्ष धुरन्धराभ्यां स्वान्ताक्ष भाव प्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। कामादि सर्प व्रजगारुडाभ्यां विवेक वैराग्य निधि प्रदाभ्यां बोध प्रदाभ्यां धृत मोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम्। हरे कृष्णा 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 हरे हरे, हरे राम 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 हरे।